नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा, शीलं च दुर्लभं तत्र विनयस्तत्र सुदुर्लभः। अयि संस्कृत समाराधकाः दर्शकाः, वार्तावल्याः नवीनमङ्कमादाय पुनः उपस्थितमस्ति वार्तावलीदलम्। एष नारायणदत्तः नमस्करोति सर्वान् सुहृद् दर्शकान्। अहं नीतीश भारद्वाजः अपि अभिवादनपुरस्सरं स्वागतं करोमि भवद्भ्यः सर्वेभ्यः संस्कृत संस्कृतिप्रियेभ्यः दर्शकेभ्यः। नीतीश, वार्तावल्यां विभिन्न प्रभागेषु सर्वादौ विविधज्ञानसंवलितं सुभाषितं प्रस्तूयते। सदां संगतेः परिपालनं सज्जनानां भवति कर्तव्यं ननु। तर्हि अद्य सज्जनानां गुणख्यापकं हिन्द्याङ्ग्लानुवादयुतं ससङ्गीतम् आस्वादयामः। सुभाषितमेतत्। काठिन्यं गिरीषु सदा मृदुता ध्रुवा प्रभा सूर्ये वैराम सज्जन हृदये सज्जन हृदये पुनः पर्वतों में कठिनाई तथा जल में मृदुता और सूर्य में शाश्वत प्रभा होती है। इसी प्रकार दुष्ट व्यक्ति के हृदय में सदैव वैर भाव, जबकि सज्जन व्यक्ति के हृदय में सदैव धैर्य और क्षमा की भावना विद्यमान रहती हैं। There is always firmness in the mountains, softness in water, and eternal brightness in sun. Similarly, there's always enmity in the mind of a wicked person, whereas tolerance and patience in the mind of a noble and righteous person. साधु शिक्षाप्रदं सुस्वरभूषितं च आसीत् सुभाषितमेतत्। एतदर्थमेव सुभाषितानां महत्ता सर्वविदिता एव। सत्यमेव। अपि च सुभाषितानाम् अनुपालनेन जीवने परिवर्तनमपि आयाति। दर्शकाः एतेन सहैव अधुना क्रमः आयातः प्रवाहिवार्तानाम्। एतस्मिन् प्रभागे भवन्तः द्रक्ष्यन्ति गतसाप्ताहिकीः देशे विदेशे च घटिताः विविधाः महत्त्वपूर्णघटनाः। प्रस्तूयन्ते इमाः प्रवाहिवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी दृश्यश्रव्य माध्यमेन विकसित भारत संकल्प यात्रायाः लाभार्थिभिः समं संवादं कृतवान्। अथ राज्येषु विकसित भारत संकल्प यात्रा प्रयाणाय दर्शितवान् हरित पताकाम्। दिसंबर मासस्य 16 दिनाङ्के विजय दिवसः आचर्यते। भारतीय सेनायाः स्वर्णिम विजयगाथा दिनमेतत् भारतस्य ऐतिहासिकं विजयं स्मारयति। गतशताब्द्याः 71तमे वर्षे एतस्मिन् दिवसे एव पाकिस्तानस्य 39,000 सैनिकाः ढाकानगरे भारतीयसेना समक्षम् आत्मसमर्पणं कृतवन्तः आसन्। अथ बांग्लादेशेन इतः एव लब्धमासीत् स्वातन्त्र्यम्। एतद्धि द्वितीयविश्वयुद्धानन्तरं बृहत्तमं सैन्यात्मसमर्पणमासीत्। त्रिदिवसीयायै भारत यात्रायै प्राप्तस्य ओमान सुल्तान पदासीनस्य हैथम बिन तारिक इत्येतस्य राष्ट्रपतिभवने औपचारिकं स्वागतं समाचरितं। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया प्रधानमन्त्रिणा नरेन्द्र मोदिना समं तदीयः मेलन कार्यक्रमः नियतः अस्ति। इतः पूर्वं सः विदेशमन्त्रिणं डॉक्टर एस जयशंकर वर्यमपि मिलितवान्। मध्यप्रदेश छत्तीसगढ़ राजस्थानेषु नवमुख्यमन्त्रिणां शपथग्रहण समारोहः अभवत्। मध्यप्रदेशे डॉक्टर मोहन यादवः, छत्तीसगढ़े विष्णुदेवरायः अथ जयपुरे भजनलाल शर्मा मुख्यमन्त्रित्वेन पदगोपनीयतायाः शपथं गृहीतवन्तः। त्रिषु अपि शपथग्रहण समारोहेषु प्रधानमन्त्री नरेन्द्र मोदी सम्मिलितः अभवत्। लोकसभायाः कार्यजाते सति बुधवासरे युवकौ अकस्मादेव दर्शकदीर्घातः कूर्दितवन्तौ। एतद् घटनाकाले लोकसभायां भाजपादलस्य सांसदः खगेन मुर्मू स्ववार्ताः प्रकाशयति स्म। लोकसभा सचिवालयस्य अनुरोधे गृहमन्त्रालयेन संसत् सुरक्षा प्रकरणे निरीक्षणाय निर्देशाः ख्यापिताः, तदर्थं समितिः च संघटिता। इसरो इत्येतस्य अध्यक्षः डॉक्टर एस सोमनाथः उक्तवान् यत् 35 यावत् भारतं स्वदेशी भारतीयान्तरिक्ष संस्थात्रस्य निर्माणम् आरप्स्यते। तेन उक्तं यत् योजनायाः अनुसारं 40 यावत् भारतीयान्तरिक्ष यात्रिणः चन्द्रमसि अवतारणाय कार्यं सम्पद्यते। काशी तमिल संगमम् इति विशिष्ट रेलयानं शुक्रवासरे चेन्नई MGR central स्थानकात् काशीं प्रति स्वयात्राम् आरभत। तमिलनाडोः राज्यपालः RN रविः एतत् प्रथमं रेलयानं हरितपताकां प्रदर्श्य प्रैषयत्। सम्पूर्ण सप्ताहस्य महत्वपूर्ण घटनाः विज्ञाय अधुना क्रमः वृत्तप्रस्तुतेः। किमस्ति विशिष्टम् अद्यतने वृत्ते नीतिश? अद्य वयं प्रस्तुमः 22 वर्षेभ्यः पूर्वं दिसंबर मासस्य 13 दिनाङ्के लोकतन्त्रस्य मन्दिरे अर्थात् संसदि घटितस्य आतङ्क्याक्रमणस्य विषये स्वीये वृत्ते। दर्शकाः आसन् तदा संसद्भवने भारतस्य तात्कालिकः प्रधानमन्त्री अटल बिहारी वाजपेयी अथ अनेके गणमान्याः नेतारः च। अस्मिन् आक्रमणे अस्माकम् आरक्षिणः अपि हुतिङ्गताः जाताः। तेभ्यः सर्वेभ्यः नः श्रद्धाञ्जलयः। सुहृद्दर्शकाः अनेन वृत्तेन जानीमः तावत् कथमेतद् आसीत् आक्रमणं, कथं च अस्माकं सैनिकाः लोकतन्त्रमन्दिरं किं वा सर्वमेव रक्षितवन्तः। एकाधिकद्विसहस्राब्दस्य दिसंबर मासिकः 13 दिनाङ्कः स एव दिवसः आसीत् यदा भारतीय लोकतन्त्रस्य मन्दिरोपमा संसद् समाक्रान्ता आक्रमणकारिभिः आतङ्किभिः। तदानीं संसदः लोकसभा राज्यसभा सदनयोः सुचारुतया विधीयमानं कार्यजातं स्थगितमासीत्। अकस्मादेव एका चतुष्चक्रीगन्त्री संसद्भवने जवीयस्या गत्या प्राविशत्। गन्त्रीतः अवतीर्य सद्यः एव लश्करे तैयबा जैशे मोहम्मद आतंकी गुल्मयोः भुषुण्डिधृताः पञ्चातङ्किनः अतिगोलिका वर्षणम् आरभन्त, यत्र महिला सुरक्षाकर्मिणं समेत्य 6 सुरक्षाकर्मिणः 3 संसद्भवनकर्मिणः वीरभावं वीरिताः वर्णिताश्च 15 कर्मिणः। कस्मिन् क्षणे का गोलिका कदा प्राणान् हरेदिति भीतिरासी तत्रोपस्थितेषु जनेषु। तदा आतङ्की प्राणहारकाः सैनिकाः दर्शितवन्तः स्वाद्भुतवीरताम्। एतस्य परिणामः एव सामरिकजयसिद्धिसाधकाः सैनिकाः 30 कलासु तान् पञ्चातङ्किनः व्यापादितवन्तः। एतस्मिन् भयावहे संसदाक्रमणे संलिप्तान् दोषिणः विज्ञाय षड्यन्त्रकारिषु मुख्यः अफजलः निगडितः, मृत्युदण्डेन च सेवितः। आक्रमणघटनान्ते संसत्सुरक्षायै सुदृढीकृतायै सुरक्षाबलैः विशेष प्रावधानानि पुनर्विधाय सिद्धं लोकमन्दिरम् अभेद्यम्। एतस्य संसदि आतङ्क्याक्रमणस्य देशेन सद्यः एव 22 वर्षपूर्तिः संस्मृता, यत्र उपराष्ट्रपतिना राज्यसभापतिना प्रधानमन्त्री नरेन्द्रमोदिना लोकसभाध्यक्षेण अनेकैश्च मन्त्रिभिः सांसदैः मन्दिरसंरक्षायै मर्यादाभावनायै च वीरभूतसैनिकेभ्यः नवसंसदि श्रद्धासुमनांसि समर्पितानि। इत्थं संसद्भवने वीरताङ्गतान् सुवीरान् तेषां राष्ट्रसेवां सर्वोच्च बलिदानं चोद्दिश्य कृतज्ञाः भारतीयाः सदा स्मरन्तो नमन्तो भविष्यन्ति। अथ भारतं प्रति अक्षिनिकोचेऽपि अस्तित्वं धूलिसात् सम्पत्स्यते इत्येवं सततं सन्देशं प्रसारयिष्यन्ति। वार्तावलिवृत्तं DD news. अहो अतीव भयावहः आसीत् अयं घटनाक्रमः। वयं सर्वान् हुतिङ्गतान् वीरान् नमामः। दर्शकाः अधुना क्रमः अस्ति त्रिज्या प्रभागस्य। यथा भवन्तः जानन्ति एव, यत् एतस्मिन् त्रिज्याप्रभागे वयं देशविदेशगतैः विशिष्टैः जनैः सह संवादं साधयामः। तर्हि अद्य सः विशिष्टः विद्वान् अस्ति पश्चिमबङ्गाल वास्तव्यः संस्कृतविद्वान् संस्कृतविभागाध्यक्षः च प्रोफेसर् अयान भट्टाचार्यः। विशिष्टः तु अस्ति एव एषः जनः, यतः अद्यतनः अतिथिः संस्कृतपराम् आधुनिकताम् अपि प्रसारयितुं सिद्धः। नमस्ते डॉक्टर अयान भट्टाचार्य महोदय, वार्तावली कार्यक्रमे भवतः हार्दिकं स्वागतं करोमि। नमो नमः, नमस्कारः। महोदय, भवतः शैक्षिकं विवरणं वीक्ष्य एतद् अवगतं यत् भवतः अध्ययनाध्यापनं सम्पूर्णतः संस्कृतेन सञ्जातं। तावत् ज्ञातुम् इच्छामि यत् साम्प्रतं वर्तमानसमये संस्कृतपरस्य शिक्षणस्य कीदृशी महत्ताम् अनुभवति भवान्? यस्मादहं पश्चिमबङ्गप्रदेशे अध्यापयामि, अत्र इदानीं संस्कृतछात्राः अधिकतया संस्कृत छात्राः अधिकतया संस्कृतं पठन्ति। तत्र विश्वविद्यालयेषु महाविद्यालयेषु च छात्राः प्रवेशं कुर्वन्ति संस्कृतं साम्मानिकतया। आङ्ग्लभाषायां संस्कृत मेजर् संस्कृत अनर्स् इति कथ्यते। तत्र साम्मानिकरूपेण तत्र शास्त्रीकक्षायां संस्कृतं पठन्ति। तदनन्तरं च तत्र एम.ए. कक्षायाम् अपि छात्राः पठन्ति। यत्र एम्प्लॉयमेंट्, तत्र नियुक्तिः यत्र भवति, यत्र नियोगस्य सम्भावना वर्तते, तत्र छात्रा आग्रहं प्रदर्शयन्ति, मेधाविनः छात्रा आगच्छन्ति। तत्र एतदपि ज्ञातुम् इच्छामि यत् संस्कृतसम्बद्धासु अनेकासु समितिषु भवान् सदस्यत्वेन संस्कृतस्य उन्नयनार्थं कार्यं समाचरति। तत्र पश्चिमबङ्गाले महाविद्यालयस्तरेषु संस्कृतस्य इतोपि उत्कर्षार्थं भवद्भिः किं विशिष्टं समाचर्यमाणमस्ति? तत्र अहम् एतत् सत्यं, बहुत्र अहं समितिषु अस्मि। तत्र अस्माकं पश्चिमबङ्गप्रदेशे एका या समस्या आसीत् पूर्वं, यत् अत्रत्या छात्राः संस्कृतछात्राः वङ्गभाषया पठन्ति स्म अधिकाधिकतया। तत्र एकस्मिन्नेव पत्रे यदि 100 अङ्काः सन्ति तर्हि तत्र 20 अङ्कानाम् उत्तरं केवलं संस्कृतेन लेख्यम्, अवशिष्टं सर्वं वङ्गभाषया लिखितुं शक्यते। एतादृशी स्थितिः पूर्वमासीत्। किन्तु मया एतत् चिन्तितम्, यदा मया अध्यापनम् आरब्धं तदैव मया चिन्तितं यत् एतादृशी स्थितिः न समीचीना। छात्रा संस्कृतछात्रा संस्कृतम् अज्ञात्वा संस्कृते किं किम् अस्ति तद् विषये केवलं परिचयं प्राप्स्यन्ति, किन्तु संस्कृतमेव न जानन्ति चेत् को लाभः? एतेन अस्माकं शास्त्ररक्षा अपि न भविष्यति, संस्कृतस्य रक्षा अपि न भविष्यति। अतएव अहं यत्र अध्यापनं कृतवान् सर्वत्र एवं कृतवान् यत् सर्वं संस्कृतेन लेख्यं, संस्कृतेन पाठनीयं, संस्कृतेन छात्रा पठिष्यन्ति, संस्कृतेन लिखिष्यन्ति। परवर्तिनि काले यदा अहम् अन्यत्र विश्वविद्यालयेषु समितिषु तत्र सदस्यत्वेन योगदानं कृतवान्, तत्रापि विशेषतः कलिकाता विश्वविद्यालये अनर्स् कक्षायां तत्र पाठ्यसूची निर्माणं जातं CBCS पद्धत्या। तत्र अहम् आसम्, अहम् एवम् उक्तवान् यत् छात्राः क्रमशः अन्ततः चरम पर्वणि ते सर्वं संस्कृतेन लिखेयुः, एवं व्यवस्थामहं कृतवान्। अतएव तत् अन्यत्र विश्वविद्यालयेषु सर्वत्र तत्र एतादृशी स्थितिरेवं वर्तते। पूर्वा स्थितिः इदानीं नास्ति, पूर्ववर्तिनी स्थितिः इदानीं नास्ति। इदानीं सर्वत्र प्रायशः पश्चिमबङ्गस्य विश्वविद्यालयेषु महाविद्यालयेषु छात्रा अधिकाधिकतया संस्कृतेन लिखन्ति। एम.ए. कक्षायां तु सर्वं संस्कृतेन लेख्यं भवति छात्रैः इदानीम्। एतत्तु बहु शोभनं यत् महाविद्यालयस्तरेषु अपि छात्राः तत्र परीक्षाक्रमे संस्कृतेन लिखन्ति। तावत् UGC अर्थात् विश्वविद्यालय अनुदान आयोगस्य पाठ्यक्रम संशोधन समित्यामपि भवतः अनुभवः अस्ति। तत्र पाठ्यक्रम संशोधनेन पाठ्यक्रम परिवर्तनं भवान् कथं पश्यति? तत्र पाठ्यक्रमस्य यत् परिवर्तनं जातं तत्र किञ्चित् सौविध्यमपि अस्ति, असौविध्यमपि वर्तते, सौकर्यम् असौकर्यम् इति द्वयमेव तत्र लक्ष्यते। एवं भावेन पाठ्यसूची निर्माणं कृतवन्तः यत् विद्यालयस्तरे शिक्षणे या न्यूनता यदि कापि स्यात् तस्या न्यूनतायाः पूर्तिः अपि भवितुमर्हति। NEP तत्र शिक्षानीत्यनुसारं वयं पाठ्यसूचेः यत् परिवर्तनं कृतवन्तः तत्र एतत् सौविध्यम् अस्ति यत् छात्राः परं यत् पठिष्यन्ति ततः प्रागेव परवर्ती पाठ्यक्रमे यत् पुस्तकमस्ति, यत् काव्यपुस्तकमस्ति, किन्तु किं काव्यं, काव्ये अलङ्कारादयः सन्ति, तेषां परिचयः यदि पूर्वं न स्यात् तर्हि सहसा छात्राः यदि एकं पुस्तकं पठन्ति, अभिज्ञानशकुन्तलं कालिदासस्य विख्यातं नाटकं, तत् पठन्ति, किन्तु नाटकं किं, दृश्यकाव्यं किं, तत्र अलङ्कारशास्त्रे नाटकस्य स्थानं किम्, एतत् यदि पूर्वं न ज्ञायते तर्हि तत् पठनं सम्यक् न भविष्यति। अत एव एवं भावेन वयं पाठ्यसूचेः निर्माणं कृतवन्तः यथा छात्राणां सौविध्यं भवेत्। आमां, क्रमेण छात्राणां सौविध्यं भवेत्। एतत् सर्वं विविच्य एव तत्र केन्द्रीय सर्वकारद्वारा, केन्द्रीय शासनद्वारा एषा नीति प्रचालिता। तस्या नीतेः किञ्चित् सुफलम् अवश्यं छात्राः प्राप्स्यन्ति, किन्तु अनेके, अहं जानामि, अनेके छात्राः सन्ति ये सम्यक् संस्कृतं न जानन्ति, सम्यक् संस्कृतं न पठितवन्तः, तेपि अनायासेन नेट् सेट् वैतरणीम् उत्तीर्य साफल्यं लभन्ते। अध्यापक पदलाभार्थमपि आवेदनं कुर्वन्ति, किन्तु अहं चिन्तयामि तेन योग्याः। कथं? तत्र MCQ तत्र पद्धत्या परीक्षा भवति, तत्र किमपि उत्तरं चितं स्यात्, भाग्यात् यदि तत् शुद्धं भवति ते मानम् अङ्कं प्राप्नुवन्ति, किन्तु एतेन तेषां योग्यताया सम्यक् परीक्षणं न भवति। तत्र वृत्तिलाभार्थं तत्र वाचनिकपरीक्षायाम् अवतीर्णा भवन्ति, तदा प्रायशः अहं बहुत्र तत्र परीक्षकरूपेण, गवेषकरूपेण, एक्स्पर्ट् रूपेण तिष्ठामि, तत्र पश्यामि नेट् सेट् परीक्षाम् उत्तीर्णः, JRF वृत्तिमपि प्राप्तवन्तः, प्राप्य गवेषणामपि कृतवन्तः, किन्तु शुद्धं संस्कृतं वक्तुं न पारयति, शुद्धं संस्कृतं न लिखति। तत्र टेक्स्ट् मध्ये, पाठ्यसूची मध्ये यः ग्रन्थः, तत्र काव्यस्य काव्यप्रकाशो भवतु अथवा भाषापरिच्छेदः, कारिकावली, मुक्तावली सहिता कारिकावली भवतु अथवा वेदान्तसारः भवतु, यत्किमपि पुस्तकम् अस्ति तत्र एकस्य वाक्यस्य यथार्थम् एकस्मिन् वाक्ये एकैकं पदमाश्रित्य यदि प्रश्नः क्रियते, सूक्ष्म सूक्ष्म प्रश्नाः क्रियन्ते तर्हि ते उत्तरं कर्तुं न पारयन्ति, उपरि उपरि पठित्वा ते आगतवन्तः। तदर्थम् अहं सर्वदा अस्माकं छात्रान् उपदिशामि यत् प्रत्येकं तत्र यदेव पुस्तकं भवतु नाम, साहित्यस्य पुस्तकं भवतु, दर्शनस्य पुस्तकं भवतु, अलङ्कारशास्त्रस्य पुस्तकं भवतु, यत्किमपि पुस्तकं भवतु, तत्र यद् मूलमस्ति, मूले यद् वाक्यमस्ति तत्र पदशः प्रत्येकवाक्यस्य अर्थः ज्ञातव्यः। तत्र यदि किमपि व्याकरणम् अस्ति, व्याकरणगता टिप्पणी यदि प्रयोजनीया तत्र वर्तते, तत्र सा टिप्पणी अपि सम्यक्तया पठनीया भवति। अन्ततः मूलं सम्यक्तया पठनीयमस्ति, मूलस्य ज्ञानम् अवश्यं स्यात्। किन्तु छात्राः किं भवन्ति, किं कुर्वन्ति, तत्र मूले यदस्ति तद् विषये किञ्चित् किञ्चित् गत्वा आगच्छन्ति, किन्तु मूलं न पठन्ति। अत्र समस्या भवति। अतः मूलं पठनीयमस्ति। ये छात्राः तेषां कृते अहम् एतद् उक्तवान्, ते यदा अध्यापनमपि करिष्यन्ति तदापि एतद् ज्ञानं प्रयोजनीयं भविष्यति। समं च ये गवेषकाः सन्ति तेषां कृते अपि मम सन्देशः वर्तते। सत्यं। संक्षेपतः भवान् एतद् वक्तुम् इच्छति यत् मूलसंस्कृतपाठानाम् अध्ययनं कर्तव्यं छात्रैः। अवश्यम् अवश्यं। गवेषणविषयेपि यद् नूतनम् अवश्यं, नूतनदृष्टिभङ्गी अवश्यं प्रकाशनीया भवति, अन्यथा गवेषणं सम्यक् न भविष्यति, सम्यक् नास्ति। आम् महोदय, यतोहि कविः भवान्, तर्हि अन्ते तावत् यदि भवदीया स्वरचिता कापि संस्कृतकविता स्यात्। अवश्यम् अवश्यम्। अहं कस्त्वं नेत्रिवरः इति नेताजी सुभाषचन्द्र विषये कविता लिखिता, तत्र अवश्यं श्रावयतु महोदय। अवश्यं तत् अहं पठामि। तत्र कस्त्वं भानुरिवोदितः सुनिबिड ध्वन्ताभिभूताम्बरे भाविर्भारत मानसे सुकटिनं जाड्यं हिमं गालयन् शौर्य व्याज सरोजिनीं विकचयं तारुण्य रागोज्ज्वलां भीहीनं शुभबोध हंसमः स्वच्छन्दतश्चारयन्। आङ्ग्ल नववर्ष दिनम् आगच्छति, तद्विषये एका कविता अपि वर्तते। नवार्क भाषा नवार्क प्रभाभासिते विश्वनीडे प्रभाते प्रबुद्धे जगद्वासी वृंदे स्वजाति स्ववृत्ति स्वधर्म प्रभिन्ने नवे वत्सरे संहतिं कामयेहं प्रयातु क्षयं दैन्य दुःखं समेषां नवे वत्सरे सौभगं कामयेहम्। अत्र मम आमन्त्रणं जातं वार्तावली कार्यक्रमे, तदर्थम् अहम् आयोजकेभ्यः साधुवादं धन्यवादं च ज्ञापयामि। अपि च ये श्रोतारः सन्ति तान् उद्दिश्य मम अयं सन्देशः यत् एषा यः वार्तावली कार्यक्रमः वर्तते तेषां समेषां कृते अयं कार्यक्रमः महते उपकाराय भविष्यति। एतदर्थं सर्वे अवश्यं एतत् वार्तावली कार्यक्रमद्वारा यः संप्रचारः भविष्यति तत्र सर्वे सावधानं श्रवणं कुर्वन्तु, योगदानं कुर्वन्तु इति मम सन्देशः। बहु समीचीनं महोदय, भवतः विचारैः अस्माकं संस्कृतानुरागिणः दर्शकाः, छात्राः, अनेके विद्यार्थिनः अवश्यमेव लाभान्विताः भविष्यन्ति इति मे विश्वासः। वार्तावली कार्यक्रमाय भवता समयः प्रदत्तः, स्वीयविचाराः संविभाजिताः अस्माभिः सह, तदर्थं भवते भूयो भूयः धन्यवादाः। नमस्ते। नमस्कार। शोभनः संवादः। अधुना हि क्रमः गीत संगीत परायाः संगीत निर्झर्याः प्रस्तुतेः। संस्कृत संगीत निर्झर्यां किमस्ति अद्य प्रस्तूयमानं गीतविशेषम् इति पश्यन्तु, आनन्दे च भवन्तु मग्नाः भवन्तः। आप्यायन्तु ममाङ्गानि वाक् प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोदनिराकरणमस्त्वनिराकरणं मेस्तु तदात्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ शान्ति शान्ति शान्तिः। सम्यक् संस्कृतं सङ्गीतमेतत्। आम्, संस्कृतमयी सङ्गीतावली कस्य चित्तेन जनयेत् झङ्कृतिं नीतिशा? उचितं वदति भवान्। दर्शकाः भवदीय प्रतिस्पन्दनानि अपि अस्मदीय चित्ते जनयन्ति झङ्कृतिम्। अतः भवद्भिः संस्कृतानुरागिभिः दर्शकैः यथा यथं प्रेषणीयानि अस्मदर्थं प्रतिस्पन्दनभूतानि पत्राणि इति विनिवेदनम्। अस्तु दर्शकाः, अधुना तु अर्धहोरावधिकः कालः बाधते अस्मान् अङ्कस्य एतस्य उपसंहरणाय। वयं तावत् पुनरपि संस्कृतमयं वार्तावल्याः अङ्कविशेषमादाय आगमिष्यामः अग्रिमे सप्ताहे। तावत् अस्मान् अनुज्ञापयन्तु, नः च नमस्कारान् स्वीकुर्वन्तु। उपनिषदं भूब्रूहीत्युक्ता त उपनिषद्ब्राह्मीं वावत उपनिषदमब्रूमेति तस्यैतपोतमः कर्मेति प्रतिष्ठा वेदाः सर्वाङ्गानि सत्यमायतनम्। यो वा एतामेवं वेदापहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति प्रतितिष्ठति। ॐ।